अथ श्रीरघूत्तम गुरुस्तोत्रम् गम्भेराशय गुम्भसम्भृतवचः सन्दर्भ गर्भोल्लसत् विबोधनाय जगताम् यस्यावतारोजनी तत्तादृक्ष दुरन्त सन्तत तपः सन्तान सन्तोषित श्रीकांतं सुगुणं रघुत्तम गुरुम् वन्दे परं देशिकम् सच्छास्त्रामलभावबोधकिरणैः भाव बोध संवर्धयन् मध्वसत् सिद्धान्ताब्धिमनन्त शिष्य नयन् उद्भूतो रघुवर्यतीर्थ जलधेस्तापत्रयं त्रासयन् यस्तं नौमि रघूत्तमाख्यशशिनम् श्रीविष्णुपादाश्रयम् उद्यन्मार्तण्ड सङ्काशम् धरं धरम् कौपेन सूत्रं च सीताराघवमानसम् श्रीनिवासेन वन्द्याङ्घ्रिम् तुलसे ध्यायेद्रघोत्तमगुरुम् सर्वसौख्यप्रदं नृणाम् रघोत्तमगुरुम् नौमि शान्त्यादिगुणमण्डितम् रघोत्तमपद द्वन्द्वकञ्ज वन्दे रघोत्तमपदार्चकम् गाम्भीर्येणार्थबाहुल्यटीका तात्पर्यबोधकम् भावबोधकृतम् नौमि भावभावित भावुकम् भावभाजम् भावजातिपरीभावपरायणम् सन्न्यायविवृतेष्टीका शेष सम्पूर्णकारिणम् टीकाम् दृष्ट्वा पेटिकानाम् निचयम् च चकारयः स्थापनाय महामतिः यच्छिष्य शिष्यशिष्याद्याष्टिप्पण्याचार्यसञ्निताः तमलम् भावबोधार्यम् भूयो भूयो नमाम्यहम् शुकेन शान्त्यादिषु वाङ्मयेषु व्यासेन धैर्येम् बुधिनोपमेयम् मनोजित्याम् मनसाम् हिपत्या रघुत्तमाख्यम् स्वगुरुम् नमामि राम राम तव पादपङ्कजम् चिन्तयामि भवबन्धमुक्तये वन्दितम् सुरनरेन्द्रमौलिभिर्ध्यायते मनसि योगिभिः सदा पिनाकि नीरसञ्जुष्ट वासमनोरमम् पिनाकि पूज्य श्रीमध्वशास्त्रवार्धिनिशाकरम् पञ्चकैर्भावबोधाख्यैर्ग्रन्थैः पञ्चलसन्मुखैः तत्त्वविज्ञापकैः स्वानामुपमेयम् पिनाकिना गाम्भीर्ये सर्वदुर्वादिगिरिपक्षविदारणे विषयेषु विरागित्वे चोपमेयम् पिनाकिना धरणे भगवन्मूर्तेर्भरणे भक्तसन्ततेः विना विना चोपमेयम् मेयम् तत्त्वप्रकाशने गुरुत्वेऽखिलोकानाम् प्रदानेऽभीष्टसन्ततेः शिष्येभ्यस्तत्त्वविज्ञानप्रदाने परमम् गुरुम् सदार रामपादाब्ज सदारतिसुधाकरम् सदारि भेदने विष्णुगदारि सदृशम् सदा रघुनाथाङ्घ्रिसद्भक्तौ रघुनाथानुजायितम् रघुनाथार्यपाण्युत्थ रघुवर्यकरोदितम् वेदेशार्चित पादाब्जम् वेदेशाङ्घ्र्यब्ज पूजकम् वन्दे रघूत्तम पदार्चकम् रघोत्तमगुरुस्तोत्रस्याष्टकम् यः पठेन्नरः रघोत्तम प्रसादाच्च स सर्वाभीष्टभाग् भवेत् यद्वृन्दावनपूर्वतः फलवते धात्री जगत्पावनी याम्यायान्तु पिनाकिनी चलदलो मूर्तित्रयाधिष्ठितः वारुण्याम् दिशि वामतः प्रतिकृतौ तिन्त्रिणी तद्वृन्दावनमध्यगो गुरुवरो भूयात्सनः श्रेयसे प्रणमत्कामधेनुम् च भजत् श्रीभावबोधकृत्पादचिन्तामणिमुपास्महे इति